चन्द्रशेखर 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 पाहि माम्। चन्द्रशेखर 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 रक्ष माम्। रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं चिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावक दग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् श्वेलनीलगलं परश्वथधारिणं मृगधारिणम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारुणभूहुताशन सोमपा निखिलाकृतिम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः।